ॐ श्री गणेशाय नमः। अथ श्री शिवगौरी स्तोत्रम्। श्रेणिपाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचोलिकां। ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रेणिपाशाभयवाञ्छितप्रदानहे अनुरक्तकरां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितं। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। निपाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां। तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचोलिकां। ललिता विभूषित निजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं। मालापुष्पसृणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीणिपाशाभयवाञ्छितप्रदानहे अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं। ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितं। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। निपाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचोलिकां। ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोंच मंच निकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पश्रिणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकला भरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तं अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीणिपाशाभयवाञ्छितप्रदानहे अनुरक्तकरां नवेन्दुचूडामखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं। ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितं। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। निपाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रिणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोंच मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं। गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रेणिपाशाभयवाञ्छितप्रदानहे अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम्। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। निपाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुसं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तं अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीणिपाशाभयवाञ्छितप्रदानहे अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं। ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितं। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। निपाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं। मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुसं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रेणिपाशाभयवाञ्छितप्रदानहे अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितं। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। पाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुसं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं। करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकला भरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीणिपाशाभयवाञ्छितप्रदानहे अनुरक्तकरां नवेन्दुचूडां मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं। ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम्। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। निपाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं। मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा। मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीणिपाशाभयवाञ्छितप्रदानहे अनुरक्तकरां नवेन्दुचूडामखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं। ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितं। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। पाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं। मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुसं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं। समञ्चिता हिन्दुकृशानुहस्ता अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानहे अनुरक्तकरां नवेन्दुचूडामखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं। ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम्। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। पाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं। मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीं। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तं अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रेणिपाशा भयवांछित प्रदान है। अनुरक्त कराम नवेन्दु चूड़ा मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं। ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितं। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। पाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं। मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभग परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीं। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रेणिपाशा भयवाञ्छितप्रदानः। अनुरक्तकरां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं। पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचल कुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपास हृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं। ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम्। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। पाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं। मालापुष्पसृणिगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीणिपाशाभयवाञ्छितप्रदानहे अनुरक्तकरां नवेन्दुचूडामखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपास हृदयं रुचौ। जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभो आत्ममायारतं देवमवधूतं दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभो चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं। ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम्। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। पाशपुष्पशरपुण्ड्रचापकः करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोञ्च मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं। मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभग परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रेणिपाशाभयवाञ्छितप्रदानः अनुरक्तकरां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभो आत्ममायारतं देवमवधूतं दिगम्बरं। भस्मोद्धूलित सर्वांगं जटाजूटधरं विभुं चतुर्बाहुमुदारांगं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम्। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्।